प्रतिसप्ताहं वार्तावल्यां दत्तावधानेभ्यः दर्शकेभ्यः विनम्रम् अभिवादनम्। अहमस्मि रेखा। अहं सुनील जोशी। दर्शकान् अभिवादये। त्वया उल्लेखिता अवधानता तयेव च प्रत्येकमपि कार्ये विशुद्धतां सन्धारयितुं शक्यते, येन हि मानवस्य प्रत्येकमपि आचरणं पूतं स्यात्। पश्यामस्तावत् किं प्रकीर्तयन्ति अस्मदीयशास्त्राणि अस्मिन् विषये। दृष्टिपूतं न्यसेत् पादं, वस्त्रपूतं जलं पिबेत्, सत्यपूतं वदेद्वाचं, मनःपूतं समाचरेत्। मनुष्य को सही मार्ग पर चलना चाहिए, कपड़े से छानकर जल पीना चाहिए, सत्ययुक्त बात कहनी चाहिए और मन से पवित्र होकर श्रेष्ठ आचरण करना चाहिए। Sanctify your actions through righteous conduct. Filter drinking water through a cloth. Purify speech through knowledge of scriptures and cleanse your mind through thought. सुनील, कायेन वाचा मनसेन्द्रियैर्वा अस्माभिः यत्किमपि आचर्यते तत्सर्वम् एतत् सुभाषितानुरूपं स्यात्। जागतिक वैश्विक घटनाक्रमेषु अपि इयमेव वृत्तिः सर्वत्र परिरक्षणीया। उचितमिदं, परं जगति तु असद्वृत्तिरपि विद्यते एव। सदसतोश्च मिश्रणमेव वार्ता इति कथ्यते। अवलोकयामस्तावत् साप्ताहिकं वार्ताप्रवाहम्। मोदी प्रशासनस्य वर्षद्वयपूर्त्यवसरे इंडिया गेट स्थले एको विशिष्टः समारोहः समायोजितः। कार्यक्रमेऽस्मिन् केन्द्रप्रशासनस्य प्रमुखयोजनानाम् उपलब्धीनां च चेतनां जनजनेषु उपपादयितुं परिचर्चा जाता। फूल रहे न धरती पर तो फल तुम कैसे पाओगे, अंश काट कर अपना तुम वंश कैसे बढ़ाओगे। बेटी बचाकर पुरुष को जागरूक बनाना है, सिर्फ अकेले में नहीं सबके कदम से कदम मिलाना है। बेटी बचाओ बेटी पढ़ाओ इस नारे को सफल बनाना है। क्या बात। केन्द्र प्रशासनस्य वर्षद्वयपूर्तिमालक्ष्य उत्तरप्रदेशे सहारनपुरे समायोजितायां विकासपर्वेत्याख्यायां जनसभायां प्रधानमन्त्री प्रावोचत् यत् प्रशासनं जनसामान्यानाम् आकाङ्क्षाः प्रपूरयितुमेवारच्यते। तत्र मोदिना प्राशासनिकचिकित्सकानां सेवानिवृत्तेः अवधिमपि संवर्ध्य वयसः 65 वर्षाणि कृतानि। प्रधानमन्त्रिणो नरेन्द्रमोदिनः ईरान यात्रावसरे उभयोर्देशयोर्मध्ये 12 सन्धयः हस्ताक्षरैः प्रमाणिताः। प्रधानमन्त्रिणा ईरान राष्ट्रपतिना साकं सम्भाष्य सुमेरचन्दविरचितं फार्सी रामायणमपि तस्मै उपायनीकृतम्। अन्यस्मिन् कार्यक्रमे श्रीमोदिना कलीला दिम्नाः इति नामधेया पाण्डुलिपिरपि विमोचिता, यद्धि पञ्चतन्त्रस्य जातककथानां चानुवादो वर्तते। राष्ट्रपतेः श्री प्रणब मुखर्जिनश्चीन यात्रावसरे देशद्वयेन 10 सन्धयः हस्ताक्षरिताः। एषु नालन्दा विश्वविद्यालयस्य, पेकिंग विश्वविद्यालयस्य च सन्धिश्चापि समाविशते। राष्ट्रपतिना ग्वाङ्झू स्थितस्य हुआलिन् मन्दिरमपि अवलोकितम्। केन्द्रीय आयुषमन्त्री श्रीपदनाइकः आयुषमन्त्रालयस्यैकं नूतनं वेबसाइट इति अन्तर्जालीय फलकम् उद्घाटयत्। अनेन अन्तर्जालीयेन वेबफलकेन सममेव अन्तर्राष्ट्रिय योगदिवसाय पोर्टल व्यवस्थापि समारब्धा। उत्तराखण्डे चमोली स्थितं हेमकुण्ड साहिब गुरुद्वारा इति सिक्ख मतावलम्बिनां धार्मिकस्थलं श्रद्धालुजनेभ्यः समुद्घाटितम्। शैत्यारम्भे अक्टूबर मासे अस्य पिधानं जातमासीत्। सर्वानन्द सोनोवालः असमस्य नूतनमुख्यमन्त्रित्वेन शपथं स्व्यकरोत्। अनेन सार्धं दशान्यैः मन्त्रिभिश्चापि शपथवचनम् अभिस्वीकृतम्। पिनराई विजयनः केरलस्य, ममता बैनर्जी पश्चिमबङ्गालस्य, जयललिता च तमिलनाडोः मुख्यमन्त्रिपदेषु समारूढाः। रेखे अनुभूतानि दर्शकवृन्देन सद्यः कालिक सांसारिक वृत्तानि, परम अपारे अस्मिन् संसारे मुख्यतः स्थैर्यम् आपादयति अध्यात्मम्। अध्यात्मं नाम स्वीयाभ्यन्तरीयम् आत्मस्वरूपान्वेषणम्, आत्मविषयकं चिन्तनम्। विषयश्चायं सुस्पष्टतया उपनिषत्सु उपबृंहितः। तर्हि ब्रह्मविद्या विषयक जिज्ञासुभ्यः अचिरमेव दिल्ल्यां सम्पन्न व्याख्यानस्य प्रस्तूयते विवरणमिदम्।
ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः कस्यचित् धनम्। भारतीय संस्कृतेः चिन्तन परम्परायाः अविच्छिन्नधारायाम् अद्वितीयस्थानम् आवहति उपनिषत् साहित्यम्। परम्परायाम् अस्याम् एकः नूतनः प्रकल्पः योजितः स्वामीनारायण अनुसन्धान केन्द्रद्वारा। अमुना अचिरमेव उपनिषदो ब्रह्मविद्या इति नाम्नी ज्ञानगोष्ठी एका समायोजिता। उपनिषद में कहा गया येनाक्षरं पुरुषं वेद सत्यं प्रोवाच ताम तत्वतो ब्रह्म विद्या। ये न जिसके द्वारा अक्षरम अक्षर तत्व का ज्ञान हो, पुरुषम श्रीमद् भगवद गीता में पुरुषोत्तम की बात की है, पुरुषोत्तम तत्व का ज्ञान हो, और तत्वतः यथार्थ ज्ञान हो, इसी को ब्रह्म विद्या कहते हैं। षड्दर्शनाचार्येण भद्रेशदास स्वामिना समाजस्य विविध क्षेत्रेभ्यः समागतेभ्यः भारतीय चिन्तन रसिकेभ्यः उपनिषद रूपम् अमृतपानं सुलभायितम्। उपनिषत्सु सर्वेषां प्रश्नानां समाधानं वर्तते, किन्तु यदि केवलं शब्दरूपेणैव उपनिषदां कण्ठपाठः क्रियते न तेन कोऽपि लाभः। युवानः यदा एतादृश्यः उपनिषदः सन्ति तेषां नित्यपाठेन नित्य अध्ययनेन भाषामाध्यमेन अध्ययनम् अनुवादमाध्यमेन वा गुरुं स्वीकृत्य वा यदि सम्यक् अध्ययनं कुर्युः अवश्यं तेषां प्रश्नानां समाधानं भवति। उपनिषदो न केवलम् अस्माकं भारतीय ज्ञानपरम्परायाः प्रत्यक्षप्रमाणत्वेन विराजन्ते, अपितु अस्माकं कृते अमृततुल्याश्चापि। दिल्लीस्थ स्वामी नारायण अक्षरधाम मंदिरे स्वामी नारायण अनुसंधान केन्द्र द्वारा उपनिषदः ब्रह्मविद्या इति नाम्ना ज्ञानसंगोष्ठी एका समायोजिता। संगोष्ठ्याम् अस्यां षड्दर्शनाचार्यः भद्रेशदास स्वामिना सामान्यतया हिंदी भाषया च ब्रह्मविद्या विषये प्रतिपादितम्। छायांकनकारेण राजेश कुमारेण सह अहं संजय दत्त सती, वार्तावलीवृत्तं डीडी न्यूज़। अहो इदं नु विदुषां सामर्थ्यमेव यत्ते अध्यात्मसदृशं कियदपि गूढविषयम् अतीव सुगमरीत्या सहजतया च बोधयितुं शक्नुवन्ति। रेखे उपनिषदः इव संगीतमपि अध्यात्मानुभूतिकरं निगद्यते। कश्चित् प्रवीण संगीतज्ञोऽपि सुमधुर गंभीर संगीतस्वरैः अस्मान् आत्मानन्दानुभूतिमेव उपपादयति। निश्चप्रचं संगीतम् आराधना स्वरूपम्। संगीतकलामेनां समर्पण भावेन आराधयन्तौ दंपती अद्य तृज्या प्रभागे संवादार्थम् अधिगतौ स्तः। गोपाल कृष्णं भावये, गोपाल गुरुपवन पुराधीश्वरं बाल गोपाल कृष्णं भावये। नमस्कारः वार्तावली दर्शकाः, अभिवादनमस्तु। वार्तावल्यां तृज्या प्रभागान्तर्गतम् अद्य अस्माभिः सह संवादाय कर्नाटक संगीत समाराधकौ दंपती वर्तेते। पी.एन्. कृष्णन् महाभागः, पत्नी अखिला कृष्णन् महाभागा च। स्वागतमस्तु भवतोः वार्तावल्याम्। तत्रादौ कृष्णन् महाभाग, कथं भवान् कर्नाटक संगीत समाराधनायै 60 वर्षेभ्यः आरभ्य अधुनावधि कार्यरतोऽस्ति? किमस्ति भवतः ऊर्जास्रोतम्? संगीतमेव ऊर्जा भवति। भक्तिमार्गे संगीतस्य प्रमुखं स्थानं भवति। तर्हि कर्नाटकसङ्गीतशैल्यां तत्र किमपि वैविध्यं वर्तते? कर्नाटकसङ्गीते दैवस्तुतिः एव वर्तते। हिन्दुस्तानी संगीते नरस्तुतिः न भवति। नरस्तुतिः न भवति, देवस्तुतिः एव भवति। देवस्तुतिः एव भवति। भवती अपि कर्नाटकसङ्गीतगायने प्रवीणा अस्ति।
भवत्या च आकाशवाण्यामपि कार्यक्रमाः दत्ताः। कश्चन अनुभवः ख्यापयतु भवती। देखिए, बचपन से ये गाना प्रैक्टिस करने से एक एक्सपीरियंस मिल जाता है। वो हमेशा घर में प्रैक्टिस करती थी। बेसिकली माय फादर इन दोस डेज ही वाज बहुत बड़ा वायलिनिस्ट थे, बहुत बड़ा वायलिन विद्वान थे, वायलिन विद्वान थे। उनके पास ही हमने सीखा है। वायलिन सिखा सकती हूँ, लेकिन वोकल मैंने अभी वायलिन स्टूडेंट है मेरे पास बहुत है, इंक्लूडिंग माय दोनों बच्चे, दे आर प्रोफेशनल वायलिनिस्ट। ऑल ओवर द वर्ल्ड मेरा स्टूडेंट्स है। अभी भी हमने वो टेलीफोन से सिखाती हूँ, अमेरिका से, फिलाडेल्फिया, इंडोनेशिया, सभी जगह से, लंदन से सब लोग सीखते हैं मेरे पास। उसके बाद भरतनाट्यम डांसर्स, वो लोग हमको आके रिक्वेस्ट किया, आप मेरे लिए बैकग्राउंड करके देना। प्रथम भरतनाट्यम नर्तकी यामिनी कृष्णमूर्ति और सोनल मान सिंह, उनके लिए भी बहुत गाई हूँ। कृष्णन महाभाग, वंशीवादने कथं भवतः अभिरुचिर्जाता, किं च तदर्थं प्रशिक्षणं भवता अधिगतम्? अहं तु बाल्यकालात् एव सङ्गीतं, गात्रसङ्गीतं, गायनसङ्गीतं, वेणुवादनं शिक्षणं च प्राप्तवान्। कुत्र च अधीतम् एतत्? मम गुरुः अस्ति फ्लूट् कृष्ण अय्यर्, पालक्काड् क्षेत्रे, केरलस्थ पालक्काड् इत्यस्य नगरे। अस्मिन्नपि वयसि, ज्येष्ठेऽस्मिन् वयसि भवती म्यूजिक के लिए एज नहीं देखना है। हमारा ग्रेट सेंट त्यागराजा बोला है, याग योग त्याग भोग पलमो संगे। यागम, योगम, त्यागम, जो करता है वो सारा आपको नाद योग में मिल जाएगा। राग योग त्याग योग पलम भोग पलम संगे, भोग पलम संगे राग सुधा रस पान मुझे से राजिल्लवे ओ मनसा राग सुधा रस। ऐसे ये नाद योगम करने से राग सुधारसो भवता अनुभूयते, मिलने से आपको जो त्यागम योगम यागम जो करना वो सारा फल आपको मिल जाएगा। इसलिए नाद योगम को, उसका लिए एज नहीं है, कोई उम्र नहीं है, वो अपना तपस जैसा है। कथम भवान संस्कृतं प्रति अभिरुचिमान् जातः? संस्कृत विषये मम अत्यधि रुचिः अस्ति आसीत्। बाल्यकालात् एव, पठनं तु कार्यवृत्त्या अनन्तरमेव पठितवान्। मम गुरुः अस्ति डॉक्टर जीतराम भट्टमहोदयः। भवता अपि कृतिरेखा रचिता अस्ति, गानकुसुमार्पणमिति, किमपि श्रावयतु भवान्। श्रावयामि। महति महादेव मनोल्लासिनीं मयरे महादेव मनोल्लासिनीं मन्दहास वदनीं मनसा स्मरामि मयरीं महादेव मनोल्लासिनीं मन्दहास वदनीं मनसा स्मरामि मयरीं महादेव मनोल्लासिनीं महाराज्ञीं शरत् शशांक वदनीं महाराज्ञीं शरत् शशांक वदनीं मधुरभाषिणीं मधुरपुरवासिनीं मधुरभाषिणीं मधुरपुरवासिनीं मयरीं
महादेव मनोल्लासिनीं मन्दहासवदनीं मनसा स्मरामि महदीं महादेव मनोल्लासिनीं। बहु शोभनं। देवी स्तुतिरस्ति एषा तु। देवीस्तुति अधुनावधि अपि भवती शिक्षयति गानं। तर्हि किमपि भवत्याः शिष्यवर्गेण सह मौनभावं यन्दावो वल्लभ इन्नेरं मौनभावं यन्दा अपराधम् अपराधं चैतन्य। कृष्णन् महाभाग, वंशीवादनेपि भवान् प्रवीणः। तत्र वयं किमपि श्रोतुम् इच्छामः वंशीवादनमपि। बहु शोभनं, श्रुतिमधुरम् आसीत् एतदपि। अतीव मनोहरः आसीत् संवादोऽयं। वार्तावलीपक्षतः साधुवादान् व्याहरामि। भूयो भूयः धन्यवादाः। धन्यवादः, बहुत धन्यवादः। सुनील, आत्मविश्वासः एव यशसः साफल्यस्य वा कुञ्जिका? नूनम् अत्र न कोऽपि सन्देहः, परं कोऽत्र प्रसङ्गः सङ्केत्यते। भवान् तु वार्तावली कार्यक्रमस्य आद्य अङ्केऽपि सूत्रसञ्चालकत्वेन अवर्तत। वार्तावली प्रवर्तनात् प्राक् कथं शङ्काकुलाः आस्म वयं? कार्यक्रमोऽयं निर्विघ्नं प्रतिष्ठास्यति वा न वा? लोकप्रियः सेत्स्यति वा न वा? अहं मन्ये वार्तावली समूहस्य आत्मविश्वासस्य एव प्रतिफलं यत् वार्तावली आगामी सप्ताहे 50 अङ्के पदम् आधास्यति। आत्मविश्वासः एव। आत्मविश्वासेनैव जीवने नैरास्य निरसनं शक्यम्। अन्यथा तु पञ्चतन्त्रे वर्णित ब्राह्मणमेव छलपरित्रासः एव सिद्ध्येत भागधेयम्। नमो नमः। संस्कृतसाहित्ये पञ्चतन्त्रकथानां लोकप्रियतायाः किमस्ति कारणं? कथं चैताः विश्वविश्रुताः संवृताः। नूनमेव पञ्चतन्त्रकथा साहित्यं सरस सरल कोमलपदललितं मनोरञ्जकं च अस्त्येव। तद्गतं भावगाम्भीर्यं सुबोधनिरूपणशैली च चमत्कृतिपूर्णा चेतोहरा च परिलक्ष्यते। अत एव आसां कथानां सार्वकालिकी प्रासङ्गिकता उपादेयता च स्वयमेव सिद्ध्यतः। तर्हि आयान्तु पश्यामस्तावद् अद्यतनीं धूर्तत्रय ब्राह्मणच्छागकथाम्। कस्मिंश्चित् अधिष्ठाने मित्रशर्मा नाम ब्राह्मणः प्रतिवसति स्म। तेन कदाचित् कञ्चित् ग्रामान्तरं गत्वा कश्चित् यजमानो याचितः। भो यजमान, आगामिन्याम् अमावास्यायाम् अहं यज्ञं यक्ष्यामि, तद्देहि मे पशुमेकम्। अथ तेन तस्मै पीवरतनुः छागः प्रदत्तः। सोऽपि तं स्कन्धे कृत्वा सत्वरं स्वपुराभिमुखं प्रतस्थे। अथ तस्य गच्छतो मार्गे त्रयो धूर्ताः क्षुच्छामकण्ठाः सम्मुखा बभूव। तैश्च तादृशं पीवरं पशुं स्कन्धे आरूढम् अवलोक्य मिथोभीतम्। अहो, कथम् एनं वञ्चयित्वा छागम् आदाय क्षुधात्राणं कुर्मः। अथ तेषाम् एकतमो वेशपरिवर्तनं विधाय सम्मुखो भूत्वा अपरमार्गेण तम् ऊचे। भो अग्निहोत्रिन्, किम् एवं हास्यकार्यम् अनुष्ठीयते यदेष अपवित्रः सारमेयः स्कन्धादिरूढो नीयते? ततश्च तेन सकोपम् अभिहितम्। अहो, किमन्दो भवान् यच्छागं सारमेयं प्रतिपादयसि?
स अब्रवीत्। हे ब्रह्मन्, कोपस्त्वया न कार्यः, यथेच्छं गम्यताम्। अथ यावत् किञ्चित् अध्वनोऽन्तरं गच्छति तावत् द्वितीयो धूर्तः सम्मुखे समुपेत्य तमुवाच। भो ब्रह्मन्, कष्टं कष्टं, यद्यपि वल्लभोऽयं ते मृतवत्सः, तथापि स्कन्धम् आरोपयितुम् अयुक्तम्। अथासौ सकोपम् इदमाह। किमन्धो भवान् यच्छागं मृतवत्सं वदसि? सोऽब्रवीत्। भगवन्, मा कोपं कुरु, अज्ञानान् मया अभिहितं तत्त्वम् आत्मरुचिं समाचर। अथ यावत् स्तोकं वनान्तरं गच्छति तावत् तृतीयोऽन्यवेशधारी धूर्तः सम्मुखं समुपेत्य तमुवाच। भोः, आयुक्तमेतत्, यत्त्वं रासभं स्कन्धादिरूढं नयसि तत् त्यज, एनं यावत् अन्यः कश्चिन्न पश्यति। ततः तृतीयधूर्तवचनं श्रुत्वा स्वमतिभ्रमं निश्चित्य छागं त्यक्त्वा ब्राह्मणः गृहं ययौ। ततस्ते त्रयो मिलित्वा तं छागम् आदाय यथेच्छया भक्षितुम् आरब्धाः। अतोऽहं ब्रवीमि, आत्मौपम्येन यो वेत्ति दुर्जनं सत्यवादिनं स तथा वञ्चते धूर्तैः ब्राह्मणश्चागतो यथा। तर्हि किमत्र अधिगतं भवद्भिः? कैतवम् अनुवर्तमानाः कितवाः शारीरवाङ्मानसैः सज्जनान् मृदुलहृदयान् आत्मसुखलाभार्थं छलयन्ति, मानवीयमूल्यबोधं च दूषयन्ति। ईदृश्यः छलनाः अधुनातने युगेऽपि प्रायः सर्वत्र पदे पदे दृष्टिपथम् आयान्ति। अतः परममृदुलैः सज्जनैरपि सर्वेषां सुखलिप्सूनां विश्वासः नैव कार्यः। अस्मदीयदैनन्दिनव्यवहारेषु च न कथञ्चिदपि आत्मविश्वासो विहातव्यः। दैव दुर्विलासः, आत्मविश्वास शून्यः असौ ज्ञानी वञ्चकैः परिवञ्चितः। परम अस्माकं दर्शकास्तु ज्ञानिनः सन्ति, आत्मविश्वासयुताः अपि। यतो हि गीतानुवाद स्पर्धकानां संख्या अनुदिनं वर्धमानैव वर्तते। प्रत्येकम् अंके प्रभागोऽयं शिखरस्य नूतनसानुम् अधिरोहति। अस्मिन् पर्याये गीतस्य सुन्दरतमानुवादाय विजेत्री अस्ति आगरा नगरात् डॉक्टर संध्या श्रीवास्तवः। महोदये अभिनन्दनानि। उपायनं चेदं स्वीकरोतु। दर्शकाः गीतानुवाद स्पर्धायाम् आयत्यामपि भवतां समेषाम् अधिकाधिकं सहभागम् अपेक्षामहे वयम्। तदर्थं नूतन स्पर्धा गीतस्य घोषणास्ति करणीया। औत्सुक्यं मे वर्धते तराम्। इयम् उत्सुकता तव नयनयोः सुस्पष्टं संलक्ष्यते। कथं न, हृदयस्य दर्पणमेव भवतः नयने। गभीरचिन्तने तु ननु नयने एव सर्वम्।
नयने अतिरिच्य न किमपि विद्यते अस्मिन् संसारे। अहो त्वया तु गीतस्य प्रथमा पंक्तिरेव विज्ञापिता। कथं? मया किमुक्तम्? नयने अतिरिच्य न किमपि विद्यते अस्मिन् संसारे। तेरी आंखों के सिवा दुनिया में रखा क्या है? ये उठे सुबह चले, ये झुके शाम ढले, मेरा जीना मेरा मरना इन्हीं पलकों के तले, तेरी आंखों के सिवा दुनिया में रखा क्या है। अस्य गीतस्य गेयतानुकूल मौलिकानुवाद प्रेषणाय अन्तिमोऽवधिरस्ति जून मासस्य 6 दिवसः। निर्णय घोषणञ्च तदनु जून मासे 11 दिनाङ्के विधास्यते। सज्जी भवन्तु भवन्तः। साम्प्रतं च भवतां स्नेहाप्लुतानि पत्राणि। विपिन तिवारी लिखति यत् भवदीयः वार्तावली कार्यक्रमोऽयम् अद्भुतः अविस्मरणीयश्चास्ति। पूजनेषु धर्मग्रन्थेषु च निगडितेयं संस्कृतभाषा भवतां सुदृढप्रयासेन अमुना जनसामान्याय प्रेरणाकरी सिद्ध्यति। धन्यवाद महोदय, अनुगृहीतास्ति वार्तावली। इंग्लैंड देशतः प्रवीण कुमारस्य मते वार्तावली कार्यक्रमः संस्कृतशिक्षणाय सहायकः। भवता तु संस्कृतगीतानां प्रसारणाय अपि निवेदितमस्ति। प्रियदर्शकाः, वार्तावल्याः वर्षपूर्तिकरः 52 अङ्कः आसन्न प्रायः। अस्य कार्यक्रमस्य अधुनावधि प्रसारिताङ्केषु केन्द्रज, त्रिज्या, व्यास, परिधि प्रभागानां ये केचनापि अंशाः भवद्भिः अतितरां रुचिकराः, मनोरञ्जकाः, बोधप्रदाः वा अनुभूताः तान् अस्मभ्यं सूचयन्तु। तदर्थं सर्वान् अङ्कान् यूट्यूब माध्यमेन द्रष्टुं पारयन्ते भवन्तः। तत्र सर्वे अङ्काः सुलभाः। वयमिमाः स्मृतिः वार्तावल्याः वार्षिकाङ्के सङ्कलय्य पुनरवलोकनमेकं प्रस्तोतुम् इहामहे। सोत्कण्ठं प्रतीक्षामहे वयम् एतदर्थम्। सम्प्रति तु विरम्यते आगाम्यङ्कम् आदाय पुनर्मेलनार्थम्। नमो नमः।